हि स्तवम् ज्ञानम् अङ्कारद्वयमद्य संस्थिता लसद्बुभिजवन्नात्मिकां दृष्टारादिझनाशि भक्तकरपस्तम्बिनीं जृम्बिणीम् लोकान्मोहयन्तीं दृशा च महासादं स्था करालाकृतिं वार्तालीं प्रणतोऽस्मि सन्ततमहं गोणीन्द्रदोप उपस्थितां श्रीकिरीरदमध्यस्तां प्रोतृमुखीं लमुसलायुधहस्तां नौमि श्रीदण्डनायिकामम्भां वाग्भवभुवाहिषि बिजत्रयदर्णवैश्च संयुक्तां कवजास्त्रलचायाय धां नौमि शुद्धवाराहीम् स्वप्नफलबोधयित्रीं स्वप्नेशीं सर्वदुःखविनिहन्द्रीं नटजनशुभकारिणीं श्रीं गिरिवदनां नौ विसच्चिदानन्दां पञ्चदशवर्णविहितां पञ्चम्याम्बाम् साध्या सदा सदा कृपालम्बा अञ्चितमणिमयभूषां चिन्तति बलतां नमामि वाराहीं विज्ञापनिर्मूलनविद्धिषीं सर्वदुःखविनिहन्द्रीं सकलजगत्तंबनचतुराम् स्त्रीस्तं कलये दशवर्णरूपं मनुवरविशदां तुरघादिराजसंरुढां शुभदां दिव्यजगत्रयवासिनीं सुगधायिनीं सदा कलये उद्धत्रीष्वां जलनिधिमक्षाम् द्रंष्टाग्रलग्नभूगोलां भक्तनदिम भक्तनदिमोदमानं मोदमानं विन्मताकारभैरविं वन्दे सप्तदशाशरजोपां सप्तोपीडमध्यगां दिव्यां भक्तातिनाशनिपुणां भवभयविध्वंसिनीं परां वन्दे नीलतुरगादिरोडां नीलाञ्चिदवस्त्रभूषणो भेदां नीलाभां सर्वतिरस्करिणीं संभावये महामाया तलशसङ्ख्यमन्त्ररूपां विरसद्दोषां विजित्रवस्त्राढ्यां सुललिततन्वीं नीलां कलये पशुवर्धमोहिनीं देवीं वैरिकृतसकलभीकरकृत्वा विध्वंसिनीं करालास्याम्

डीं नौमि धूमाकारविहारां धूमानलसन्निभां सदा मत्तां परिपन्दयोदहन्त्रीं वन्दे नित्यं चतुम्रवाराहीं वर्णचतुर्विंशतिहां मन्द्रेठीम् शपृष्ठस्ता उग्राग्राम्बिनीलदेहां ध्याये किलिभक्तदेवतां नित्यं बिन्दुगणदात्मकोणां गजदलाभस्तात्रयात्मिकां दिव्याम् सदनत्रयशंशोभिधक्रस्तां नौमी सिद्ध वाराहीं वाराहि स्तोत्र मे दध्यः प्रभटे भक्तिसंयुक्तः सर्वे प्राप्नोति सर्वदं सर्वसौख्यास्पदं पदम् वाराहि स्तोत्रमे दद्यः प्रबटे भक्तिसंयुक्तः सर्वे प्राप्नोति सर्वदं सर्वसौख्यास्पदं पदम्